ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। दशश्लोक्याः नवमं श्लोकं पठामः। अपिव्यापकत्वाद् हि तत्त्वप्रयोगात् स्वतः सिद्धभावादनन्याश्रयत्वात् जगत्तुच्छमेतत्समस्तं तदन्यत् तदेकोऽवशिष्टः शिवः केवलोऽहम्। तद्बाधग्राहकाभावाच्चेत्यादि अनुक्तसमुच्चयार्थः अपि शब्दः। एतावत्पर्यन्तम् अस्माभिर्विचारितमिति मन्ये। ततः परं व्यापकत्वात् इति पदं योजयति। अथ यदल्पं तन्मर्त्यम् इति श्रुतेः परिच्छिन्नत्वतुच्छत्वयोः समव्याप्तत्वात् परिच्छिन्नत्वनिवृत्त्या तुच्छत्वनिवृत्तिरित्याह। अथ यदल्पं तन्मर्त्यम् इति श्रुतिः। यत् अल्पम्, अल्पम् इत्युक्ते परिच्छिन्नं, तत् मर्त्यम्, मर्त्यम् इत्यनेन तुच्छत्वमभिप्रेतम्, मिथ्यात्वम्। यत् अल्पं भवति तत् मिथ्या, तुच्छम्। यत्र यत्र अल्पत्वं तत्र तत्र तुच्छत्वम् इति व्याप्तिः। इति श्रुतेः परिच्छिन्नत्वतुच्छत्वयोः समव्याप्तत्वात्। परिच्छिन्नत्वतुच्छत्वयोः समव्याप्तत्वं वर्तते। समव्याप्तत्वम् इत्युक्ते यत्र यत्र परिच्छिन्नत्वं तत्र तत्र तुच्छत्वम् इति व्याप्तिरपि समीचीना। यत्र यत्र अल्पत्वं तत्र तत्र तुच्छत्वम् इति व्याप्तिरपि समीचीना। तथैव यत्र यत्र तुच्छत्वं तत्र तत्र अल्पत्वम् इत्यपि व्याप्तिः भवति। तदेव समव्याप्तम् इत्युच्यते। कदाचित् व्याप्तिः स्यात् किन्तु समव्याप्तिर्न स्यात्। यथा यत्र यत्र धूमः तत्र तत्र वह्निः
इति व्याप्तिः साधीयसी, किन्तु यत्र यत्र वह्निः तत्र तत्र धूमः इति भवति वा? न भवति। कदाचित् धूमं विनापि वह्निः भवेत्। तस्मात् धूमवह्न्योः समव्याप्तत्वं नास्ति। किन्तु अत्र तथा नास्ति। अत्र यत्र यत्र परिच्छिन्नत्वं तत्र तत्र तुच्छत्वं, तथैव यत्र यत्र तुच्छत्वं तत्र तत्र परिच्छिन्नत्वं। तस्मात् तुच्छत्वपरिच्छिन्नत्वे समव्याप्ते परिच्छिन्नत्व तुच्छत्वयोः समव्याप्तत्वात् परिच्छिन्नत्व निवृत्त्या तुच्छत्व निवृत्तिः। यदि परिच्छिन्नत्वं निवृत्तं तर्हि तुच्छत्वम् अपि निवृत्तं भवति। यत्र क्वचित् यदि क्वचित् परिच्छिन्नत्वं नास्ति तत्र तुच्छत्वं न भवितुमर्हति। तस्मात् व्यापकत्वादिति हेतोः ब्रह्मणः तुच्छत्वं परिहृतं भवति। व्यापकत्वादित्युक्ते अपरिच्छिन्नत्वादित्यर्थः। व्यापकत्वादित्यनेन ब्रह्मणः परिच्छिन्नत्वं निवृत्तं भवति। तस्मात् तत्समव्याप्तस्य तुच्छत्वस्यापि निवृत्तिर्भवति। व्यापकत्वादिति ब्रह्मणः व्यापकत्वं कथं निश्चेतुं शक्यते इति चेत् तत्रापि श्रुतिर्वर्तते। सर्वं खल्विदं ब्रह्मेति सर्वात्मत्वोपदेशेन देशकालापरिच्छिन्नत्वात्। सर्वं खल्विदं ब्रह्म इति सर्वात्मत्वोपदेशेन ब्रह्मणः सर्वात्मत्वम् उपदिष्टं वर्तते श्रुतौ। तस्मात् देशकाल अपरिच्छिन्नत्वात् यत् सर्वात्मा भवति तत् देशकालापरिच्छिन्नं भवति। देशस्य कालस्य अपि आत्मा ब्रह्मैव। तस्मात् देशकालादि ब्रह्म परिच्छेत्तुं नार्हन्ति इति कृत्वा ब्रह्मणः अपरिच्छिन्नत्वं सिद्ध्यति। एवं सति ब्रह्म एव अपरिच्छिन्नं वा ब्रह्मणः अन्यदपि किञ्चित् अपरिच्छिन्नम् अस्ति वा इति चेत् क्वचिदुक्तं वर्तते आकाशः। आकाशः अपरिच्छिन्नत्वे व्यापकत्वे दृष्टान्तत्वेन क्वचिदुपात्तं वर्तते शास्त्रेषु। तस्मात् आकाशः अपि ब्रह्मवत् अपरिच्छिन्नो वा इति प्रश्नः आयाति। तदा एवमुच्यते आकाशः वस्तुतः अपरिच्छिन्नो न भवति। आकाशस्यापि परिच्छेदो वर्तते। यद्यपि आकाशस्य देशपरिच्छेदः न स्यात्
तथापि वस्तुपरिच्छेदः अस्ति। तस्मात् आकाशः अपरिच्छिन्नो न भवति। तथापि श्रुतौ क्वचित् शास्त्रेषु क्वचित् आकाशस्य अपरिच्छिन्नत्वम् उक्तं दृश्यते। तत् कथमुपपद्यते इति चेत् उपचारादित्युच्यते। आकाशः महान् अस्ति, तत्र आपेक्षिकमहत्त्वं वर्तते। आपेक्षिकमहत्त्वं इत्युक्ते अन्येभ्यः वस्तुभ्यः आकाशः महान् भवति। महत्त्वम् आश्रित्य आत्मनः अपरिच्छिन्नत्वम् उपचर्यते क्वचित् शास्त्रेषु। उपचारात् आकाशस्य अपरिच्छिन्नत्वं वर्तते, न तु वस्तुतः आत्मा अपरिच्छिन्नः। आत्मा आकाशः वस्तुतः अपरिच्छिन्नो न भवति, किन्तु महत्त्वहेतोः आकाशे अपरिच्छिन्नत्वम् उपचर्यते। तस्मात् वस्तुतः कः महान् भवति, न कः अपरिच्छिन्नः इत्युक्ते ब्रह्म एव अपरिच्छिन्नं भवति। तस्मात् अपरिच्छिन्नं सत्यम् इत्युक्ते, परिच्छिन्नं मिथ्या इत्युक्ते अपरिच्छिन्नं सत्यम् इत्यभिप्रायः। अपरिच्छिन्नं सत्यम् इत्युक्ते कश्चन एवं पृच्छेत्, तर्हि आकाशः अपि अपरिच्छिन्नत्वात् सत्यं सत्यः स्यादिति। तथा नास्ति। कुतः? आकाशस्य वास्तवम् अपरिच्छिन्नत्वं नास्ति। तस्माद् आकाशस्य सत्यत्वं न शङ्कनीयम् इत्यभिप्रायः। सर्वं खल्विदं ब्रह्मेति सर्वात्मत्वोपदेशेन देशकालापरिच्छिन्नत्वात्। देशकाल अपरिच्छिन्नत्वात् अत्र वस्तु इत्यपि द्रष्टव्यम्। देशकाल वस्तु अपरिच्छिन्नत्वात् ग्रन्थे नास्ति, किन्तु अस्माभिरवगन्तव्यम्। देशकाल वस्तु अपरिच्छिन्नत्वात् आत्मनः ब्रह्मणः सत्यत्वं सिद्ध्यति। व्यापकत्वादिति हेतोः ब्रह्मणः सत्यत्वं सिद्ध्यति। एवं सति आकाशादीनामपि व्यापकत्वात् सत्यत्वं स्याद्वा इति चेत् न, तथा न भवति। कुतः? आकाशादीनांच देशकालपरिच्छिन्नत्वे अपि। आकाशादीनां देशकालपरिच्छिन्नत्वं वर्तते। वस्तुतः वस्तुपरिच्छेदः अभिप्रेतः अत्र। आकाशादीनां परिच्छेदः अस्ति। प्रायः आकाशस्य देशपरिच्छेदः नास्ति इति वक्तुं शक्यते। कुतः? आकाशः एव देशः। तस्मात् आकाशस्य देशपरिच्छेदः नास्ति इत्यपि यदि उच्यते, तथापि कालपरिच्छेदः अस्ति। आकाशस्यापि सृष्टिः श्रूयते, लयोऽपि श्रूयते इति कृत्वा कालपरिच्छेदः अस्ति। तथैव वस्तुपरिच्छेदोऽप्यस्ति इति कृत्वा आकाशस्य परिच्छिन्नत्वं सिद्ध्यति। तथापि क्वचित्
आकाशस्य अपरिच्छिन्नत्वं कथम् उच्यते शास्त्रेषु इति चेत् आपेक्षिकमहत्त्वेन व्यापकत्वोपचारात्। आकाशस्य व्यापकत्वम् उपचारमात्रम्। उपचारोऽपि कथं सिद्ध्यति इति चेत् आपेक्षिकमहत्त्वेन। आकाशस्य आपेक्षिकं महत्त्वं वर्तते। अन्यापेक्षया आत्मनः आकाशस्य महत्त्वम् अस्ति। महत्त्वम् आश्रित्य आत्मनः व्यापकत्वम् उपचर्यते। यथा समुद्रोऽपि अपरिच्छिन्नः इति कदाचित् कविभिरुच्यते। अपारः सागरः इति। वस्तुतः सागरः अपारो न भवति, तस्य पारः अस्ति। तथापि कविभिः अपारः इत्युपचारेण कथ्यते। तथैव आकाशः अपि व्यापकः अपरिच्छिन्नः इति क्वचित् उपचर्यते। इदानीं हितत्वप्रयोगात् इत्यस्य सम्बन्धः। अपिव्यापकत्वात् हितत्वप्रयोगादित्यस्ति मूले। तस्य सम्बन्धः इदानीम् उच्यते। तत्र प्रश्नः, ननु सर्वव्यापकत्वेन नित्यत्वात् भावरूपत्वाच्च आत्मा न दुःखनिवृत्तिरूपः। नापि सुखरूपः। सुखस्य अनित्यत्वेन नित्यात्मस्वरूपत्वानुपपत्तेः। तथा च आत्मस्वरूपो मोक्षः अपुरुषार्थ एव इत्याशङ्क्य नेत्याः। अस्माभिः मोक्षः आत्मस्वरूपम् एव इत्यभ्युपगम्यते। मोक्षः आत्मस्वरूपमेव इति। तत्र अयं प्रश्नः, आत्मनः स्वरूपं नित्यं भवति। आत्मा नित्यः। यदि आत्मा नित्यः तर्हि तस्य आत्मनः पुरुषार्थत्वं कथं सिद्ध्यति इति प्रश्नः। नित्यस्य आत्मनः पुरुषार्थत्वं कथं सिद्ध्यति इति। तत्र हेतुः, पुरुषार्थः कः अस्माकं पुरुषार्थो भवति। पुरुषार्थः प्रायः द्विविधो दृश्यते। सुखप्राप्तिः दुःखनिवृत्तिः चेति पुरुषार्थद्वयं वर्तते। सर्वैः एतद्वयमेव इष्यते लोके। मया सुखं प्राप्तव्यम् इति इच्छा भवति। मम दुःखस्य निवृत्तिर्भवेत् इत्यपि इच्छा भवति। वस्तुतः एतद्वयमेव पुरुषार्थः। प्रायः वयं कामः धर्मः अर्थः इत्येवं वदामः, किन्तु धर्मादिकाः अपि एतयोरेव अन्तर्भवति सर्वं। धर्मानुष्ठानम् अपि
अस्माभिः कुतः क्रियते? एतदर्थमेव क्रियते। अर्थस्याप्यपेक्षा कुतः क्रियते? सुखप्राप्त्यर्थं वा दुःखनिवृत्त्यर्थं वा क्रियते इति कृत्वा वस्तुतः एतद्वयमेव अस्माकं पुरुषार्थः। इदानीं पूर्वपक्षी ब्रूते, यदि आत्मा नित्यो भवति तर्हि तस्य दुःखनिवृत्तित्वं न स्यात्। आत्मा दुःखनिवृत्तिः इति वक्तुं न शक्यते। आत्मनि दुःखनिवृत्तित्वं नास्ति। कुतः दुःखनिवृत्तित्वं नास्ति इत्युक्ते, दुःखनिवृत्तिः इत्युक्ते भावः वा अभावः वा, भावरूपा वा अभावरूपा वा दुःखनिवृत्तिः। दुःखनिवृत्तिः भावरूपा वा अभावरूपा वा? अभावरूपा भवति। निवृत्तिः इत्युक्ते अभावः। किन्तु आत्मा तु भावरूपः। आत्मा अभावो न भवितुमर्हति। आत्मा नाम भावरूपः। तस्मात् भावरूपस्य आत्मनः दुःखनिवृत्तित्वं न भवितुमर्हति। आत्मनि दुःखनिवृत्तित्वं नास्ति। तस्मात् दुःखनिवृत्तिरूपः पुरुषार्थः आत्मा न भवितुमर्हति। एवं सति सुखप्राप्तिरूपः पुरुषार्थो भवितुमर्हति वा आत्मा? पूर्वपक्षी ब्रूते, आत्मा सुखप्राप्तिरपि न भवितुमर्हति। कुतः? सुखप्राप्तिः प्रायः लोके कदाचित् दृश्यते। इदानीं मया सुखं प्राप्तम् इति। सुखप्राप्तिः अनित्या भवति। लोके अस्माकं सुखानुभवः अनित्यः एव दृष्टः। केनचित् नित्यस्य सुखस्य अनुभवः न दृष्टः लोके। कदाचित् सुखं जायते, ततः परं गच्छति। तस्मात् सुखम् अनित्यं भवति। तस्मात् नित्यस्य आत्मनः अनित्यभूतं सुखप्राप्तित्वं न भवितुमर्हति। अनित्यरूपा सुखप्राप्तिः नित्यस्य आत्मनः न भवितुमर्हति। अनित्यरूपा सुखप्राप्तिः नित्यः आत्मा न भवितुमर्हति। आत्मा सुखप्राप्तिरूपो न भवितुमर्हति। कुतः? सुखप्राप्तिः अनित्या, आत्मा नित्यः इति। तस्मात् आत्मनः पुरुषार्थत्वम् आक्षिप्यते। ननु सर्वव्यापकत्वेन नित्यत्वात् भावरूपत्वाच्च आत्मा भावरूपः। तस्मात् आत्मा दुःखनिवृत्तिरूपः न। आत्मा न दुःखनिवृत्तिरूपः, नापि सुखरूपः। आत्मा सुखरूपोऽपि न भवति। कुतः? सुखस्य अनित्यत्वेन नित्यात्मस्वरूपत्वानुपपत्तेः सुखम् अनित्यं भवति। तस्मात् सुखं नित्यस्य आत्मनः स्वरूपं न भवितुमर्हति। तथा च आत्मस्वरूपः मोक्षः अपुरुषार्थः एव
एवं सति आत्मस्वरूपः मोक्षः अपुरुषार्थः एव इति आशंक्य इति पूर्वपक्षिणः आशंका नेत्याह सिद्धान्ती तस्य समाधानमाह नेति एवं न भवति। कुतः? तत्र हेतुः हितत्वप्रयोगादिति। हितत्वप्रयोगात् इत्युक्ते आत्मनः हितत्वात्, हितत्वेन सह आत्मनः योगो वर्तते। प्रयोगः इत्युक्ते योगः, सम्बन्धः। आत्मनः हितत्वेन सह सम्बन्धो वर्तते इत्युक्ते आत्मनि हितत्वं वर्तते। आत्मा हितः इत्यभिप्रायः। हितः इत्युक्ते आत्मा पुरुषार्थरूपः इति। हितत्वं पुरुषार्थत्वम्। अत्र हितत्वम् इत्यनेन पुरुषार्थत्वं विवक्षितम्। आत्मनः हितत्वं पुरुषार्थत्वं श्रूयते। तदेतत् प्रेयः पुत्रात् प्रेयो वित्तात् प्रेयोऽन्यस्मात् सर्वस्मात् अन्तरतरं यदयमात्मा इति श्रुतिषु बहुषु प्रदेशेषु आत्मनः परमपुरुषार्थत्वं श्रूयते। तदेतत् प्रेयः पुत्रात्। आत्मा पुत्रादपि प्रेयः, प्रियतरः। प्रेयो वित्तात्, वित्तादपि प्रियतरः आत्मा। अन्यस्मात् सर्वस्मात् प्रेयः, सर्वेभ्यः अपि अनात्मभ्यः आत्मा प्रियो भवति इत्युक्ते आत्मा अत्यन्तं प्रियो भवति। अन्तरतरं यदयमात्मा इति। यो वै भूमा तत्सुखं। भूमा आत्मा एव सुखं भवति। वस्तुतः आत्मा एव सुखं भवति। एषः परम आनन्दः। एष ह्येवानन्दयाति। विज्ञानमानन्दं ब्रह्म इत्यादिभिः श्रुतिभिः तस्य परमानन्दरूपत्वोपदेशात्। श्रुतिभिः आत्मनः परमानन्दरूपत्वम् उपदिष्टं वर्तते। तस्मात् आत्मनः परमपुरुषार्थत्वं सिद्धं भवति। तस्य च नित्यत्वेपि लोके धर्मजन्य तत्तदन्तःकरणवृत्तिव्यङ्ग्यतया तदुत्पत्तिविनाशोपचारः। इदानीं श्रुत्या किम् अभिहितम्? आनन्दः आत्मा एव। आत्मा एव आनन्दः इति पूर्वपक्षिणा आशंकितमासीत्। सुखं नित्यं, सुखम् अनित्यं भवति इति। किन्तु श्रुत्या, श्रुतिप्रमाणेन, श्रुतिप्रमाणावष्टम्भेन सिद्धान्तिना किमुक्तमस्ति? सुखं तु वस्तुतः आत्मस्वरूपमेव इति। आत्मस्वरूपत्वात् सुखस्य नित्यत्वं वर्तते। सुखम् अनित्यं न भवति, सुखं तु नित्यम् एव। तस्य च नित्यत्वे अपि सुखं नित्यं भवति। एवं सति अस्माभिः
सुखस्य अनित्यत्वं कथम् अनुभूयते? लोके अस्माभिः सुखम् अनित्यम् इति कथमुच्यते? तत्र इयं व्यवस्था वर्तते। तस्य च नित्यत्वे अपि लोके धर्मजन्य तत्तदन्तःकरणवृत्तिव्यङ्ग्यतया, लोके इत्युक्ते अज्ञानदशायाम् आत्मनः स्वरूपभूतम् अपि सुखम् आवृतं तिष्ठति। तस्मात् कदाचित् धर्मजन्य तत्तदन्तःकरणवृत्तिव्यङ्ग्यतया काचित् अंतःकरणवृत्तिः उदेति। कदाचित् इयम् अंतःकरणवृत्तिः धर्मजन्या भवति, अस्माकं पुण्येन जायते। तादृश्याम् अंतःकरणवृत्तौ सुखम् अभिव्यज्यते। आत्मनः स्वरूपभूतं सुखम् अंतःकरणवृत्तौ कदाचिद् अभिव्यज्यते अज्ञानदशायां। तदैवास्माभिरुच्यते मयेदानीं सुखं प्राप्तमिति। तस्मात् यद्यपि स्वरूपभूतं सुखं नित्यमेव, तथापि अज्ञानदशायां स्वरूपभूतं सुखम् आवृतं तिष्ठति। कदाचित् धर्मजन्यान्तःकरणवृत्त्या अभिव्यज्यते। तस्मात् अंतःकरणवृत्त्युत्पत्तौ सुखस्य उत्पत्तिः उपचर्यते। इत्युक्ते अंतःकरणवृत्तिरेव अस्माभिः सुखमिति चिन्त्यते। वस्तुतः तथा नास्ति। अंतःकरणवृत्तिरेव सुखं न भवति। अंतःकरणवृत्तिः सुखस्य अभिव्यञ्जिका भवति। किन्तु अस्माभिः अंतःकरणवृत्तिरेव सुखम् इति चिन्त्यते। तस्मात् सुखस्य अनित्यत्वं वस्तुतः सुखस्य अनित्यत्वं न भवति, तत् अंतःकरणवृत्तेः अनित्यत्वं भवति। तदुत्पत्तिविनाश उपचारः, सुखोत्पत्तिविनाशस्य उपचारो भवति अंतःकरणवृत्तौ। अज्ञानव्यवहितस्य च तस्य अप्राप्तस्य इव ज्ञानमात्रात् अविद्यानिवृत्त्या प्राप्तिरिव भवतीति तदुद्देशेन मुमुक्षुप्रवृत्त्युपपत्तिः। यदि सुखम् आत्मनः स्वरूपं तर्हि तदर्थं मुमुक्षूणां प्रवृत्तिः कथमुपपद्यते इति प्रश्नः। यत् स्वरूपमेव भवति तत् प्राप्तमेव। तस्मात् तदर्थं प्रवृत्तिः कथमुपपद्यते मुमुक्षूणाम् इति चेत्, यद्यपि वस्तुतः सुखं प्राप्तमेव भवति सर्वेषां, तथापि अज्ञानव्यवहितस्य अज्ञानेन व्यवहितं तिष्ठति तत्सुखं। तस्य अप्राप्तस्य इव भवति।
यद्यपि वस्तुतः प्राप्तमेव तथापि अप्राप्तम् इव भवति सुखम्। तस्मात् ज्ञानमात्राद् अविद्यानिवृत्त्या प्राप्तिः इव भवति। ज्ञानमात्रात् इत्युक्ते तत्र सुखस्य प्राप्तौ कर्म न अपेक्षितम्, ज्ञानम् एव तत्र साधनं भवति। ज्ञानमात्रात् अविद्यानिवृत्त्या प्राप्तिः इव भवति। अप्राप्तम् इव भवति, प्राप्तम् इव भवति सुखम्। तस्मात् तदुद्देशेन मुमुक्षुप्रवृत्त्युपपत्तिः। अध्यस्तस्य प्रपञ्चस्य दुःखरूपस्य अधिष्ठानत्वात् स एव अभाव इति दुःखाभावरूपत्वेनापि तस्य पुरुषार्थता। एतावत्पर्यन्तं सुखरूपत्वेन आत्मनः पुरुषार्थता अभिहिता, उपपादिता। इदानीं दुःखनिवृत्तिरूपत्वेनापि आत्मनः पुरुषार्थत्वमस्ति इत्युच्यते। आत्मनः दुःखनिवृत्तित्वं कथं भवति इति चेत् सिद्धान्ते निवृत्तिः इत्युक्ते अभावः इति नाभ्युपगम्यते। दुःखस्य निवृत्तिः इत्युक्ते अधिष्ठानस्वरूपम् एव इति सिद्धान्तः। निवृत्तिरात्मा मोहस्य ज्ञातत्वेनोपलक्षितः। निवृत्तिरात्मा मोहस्य ज्ञातत्वेनोपलक्षितः। दुःखनिवृत्तिर्वा अज्ञाननिवृत्तिर्वा सिद्धान्ते आत्मस्वरूपम् एव इति स्वीक्रियते, न तु अभावरूपः। भावरूपः एव भवति। अध्यस्तस्य प्रपञ्चस्य दुःखरूपस्य अधिष्ठानत्वात् आत्मा दुःखरूपस्य अध्यस्तस्य प्रपञ्चस्य अधिष्ठानं भवति। तत् अधिष्ठानम् एव दुःखस्य अभावः, दुःखस्य निवृत्तिः इति सिद्धान्तिनः अभिप्रायः। वस्तुतः अभावः इत्युक्ते कश्चन अन्यः पदार्थः अस्ति इत्यस्माभिर्नाभ्युपगम्यते। अभावः इत्युक्ते अधिकरणस्वरूपमेव। यथा भूतले घटाभावः इत्युच्यते। घटाभावः इत्युक्ते किं? तत्र अभावनामकः कश्चन अन्यः पदार्थः अस्ति इति नाभिप्रायः। अभावः इत्युक्ते अधिकरणस्वरूपमेव, भूतलम् एव घटाभावः इत्युच्यते। यथा अत्र भूतलं वर्तते, घटः अस्ति वा इति चेत् नास्ति इति वदामः। घटः नास्ति इत्युक्ते किं? घटाभावः। अत्र घटाभावः अस्ति, भूतलम् अस्ति। कति पदार्थाः सन्ति? पदार्थद्वयमस्ति वा? एकः पदार्थः भूतलम्, अपरः घटाभावः इति पदार्थद्वयं तु नास्ति वस्तुतः, एकः एव पदार्थः अस्ति। तस्मात् अभावः इत्युक्ते अधिकरणस्वरूपमेव इति सिद्धान्तः। तदा शक्योच्यते अध्यस्तस्य प्रपञ्चस्य दुःखरूपस्य अधिष्ठानत्वात्
सः एव अभावः, आत्मा एव अभावः, प्रपञ्चस्य अभावः इति दुःखाभावरूपत्वेनापि तस्य पुरुषार्थता। तस्मात् दुःखाभावत्वम् अपि आत्मनि वर्तते, दुःखनिवृत्तित्वम् अपि आत्मनि वर्तते इत्येतत् सिद्ध्यति। तस्मात् दुःखनिवृत्तिरूपत्वेनापि आत्मनः पुरुषार्थत्वे कापि हानिर्नास्ति। इदानीम् अन्यः प्रश्नः, ननु मोक्षे सुखं संवेद्यते न वा? अयं पूर्वपक्षः। मोक्षे यत् सुखं वर्तते तत् सुखं संवेद्यते वा न वा, अनुभूयते वा न वा इति प्रश्नः। न आद्यः, पूर्वपक्षी स्वयमेव निराकरोति, पक्षद्वयमपि निराकरोति। न आद्यः इत्युक्ते सुखं संवेद्यते इति पक्षः न। कुतः? तदानीं देहेन्द्रियाद्यभावेन तद्व्यञ्जकाभावात्। तदानीम् इत्युक्ते मोक्षदशायां देहेन्द्रियाद्यभावेन, मोक्षदशायां देहेन्द्रियादयः न तिष्ठन्ति। तस्मात् तद्व्यञ्जकाभावात् सुखव्यञ्जकः, सुखव्यञ्जकं किमपि नास्ति। यथा इदानीं संसारदशायां देहेन्द्रियादीनि सुखस्य व्यञ्जकानि भवन्ति। अंतःकरणं वर्तते, अंतःकरणवृत्तिरपि वर्तते। तस्मात् संसारदशायां सुखस्य व्यञ्जकं वर्तते, किन्तु मोक्षदशायां सुखस्य व्यञ्जकं किमपि नास्ति। व्यञ्जकाभावेपि तत्संवेदनाभ्युपगमे संसारदशायामपि तथा प्रसंगात्। व्यञ्जकाभावे अपि, यदि व्यञ्जकाभावे अपि मोक्षदशायां सुखम् अनुभूयते इत्युच्यते, तर्हि संसारे अपि सदा सुखानुभवप्रसंगः स्यात्। यदा व्यञ्जिका वृत्तिर्नास्ति संसारे, तदापि सुखस्य अनुभवः स्यात्। कुतः? व्यञ्जकः न अपेक्षितः इत्यभ्युपगतं भवति पदा। तदानीं मोक्षदशायां देहेन्द्रियाद्यभावेन तद्व्यञ्जकाभावात् इत्युक्तम्। तदा पूर्वपक्षी, तदा सिद्धान्ती एवं चोदयेत्। एवं सति व्यञ्जकाभावेपि मोक्षदशायां सुखम् अनुभूयते इति। तदा पूर्वपक्षी ब्रूते, एवं अंगीकारे सति संसारदशायां यदा व्यञ्जकाकारा वृत्तिर्नास्ति, तदापि सुखानुभवः संसारदशायामपि स्यादिति। व्यञ्जकाभावेपि तत्संवेदनाभ्युपगमे संसारदशायाम् अपि तथा प्रसंगात्। अवगम्यते खलु? न? आदौ अत्र पूर्वपक्षी एवं पृच्छति, मोक्षे इत्युक्ते मोक्षदशायां सुखं संवेद्यते वा न वा, सुखम् अनुभूयते वा न वा इति पूर्वपक्षिणा पृष्टम्। तत्र पूर्वपक्षिणैव विकल्पद्वयं स्थाप्यते, विकल्पद्वयं निराक्रियते पूर्वपक्षिणैव। न आद्यः, आद्यः न भवितुमर्हति। आद्यः इत्युक्ते
सुखं संवेद्यते इत्ययं पक्षः न भवितुमर्हति, न साधीयात्। कुतः न इत्युक्ते तदानीं देहेन्द्रियाद्यभावेन तद्व्यञ्जकाभावात्। तदानीं मोक्षदशायां देहेन्द्रियादीनाम् अभावेन तद्व्यञ्जकाभावात्, सुखव्यञ्जकाभावात् इत्युक्तम्। तदा सिद्धान्ती ब्रूयात् मोक्षदशायां सुखव्यञ्जकं मा भूत्, तथापि व्यञ्जकं विना एव मोक्षदशायां सुखस्य अनुभवो भवति इति यदि सिद्धान्ती ब्रूते, तदा पूर्वपक्षी एवं ब्रवीति, किं यदि व्यञ्जकाभावेति तत्संवेदनम् अभ्युपगम्यते। मोक्षदशायां यदि व्यञ्जकस्य अभावे अपि सुखस्य संवेदनम् अभ्युपगम्यते, एवं सति इदानीमपि तथैव स्यात्। संसारदशायामपि व्यञ्जकस्य अपेक्षा न स्यात्। इति पूर्वपक्षिणः उत्तरम्। व्यञ्जकाभावेऽपि तत्संवेदनाभ्युपगमे संसारदशायामपि तथा प्रसंगात्। तथा प्रसंगात् इत्युक्ते व्यञ्जकाभावेऽपि तत्संवेदनप्रसंगात्। किन्तु संसारदशायां तथा न भवति इत्यस्माभिः ज्ञायते एव। तस्मात् व्यञ्जकाभावे अपि सुखस्य अनुभवः न भवितुमर्हति। तस्मात् मोक्षदशायां सुखस्य संवेदनम् अस्तीति पक्षः निराकृतो भवति। न द्वितीयः इत्युक्ते मोक्षं न संवेद्यते, मोक्षदशायां सुखं न संवेद्यते इति पक्षः अपि न साधीयात्। कुतः? एवं सति अपुरुषार्थतापत्तेः मोक्षः अपुरुषार्थः स्यात्। यदि मोक्षदशायां सुखं न संवेद्यते, सुखं न अनुभूयते, तर्हि मोक्षः अपुरुषार्थः स्यात्। अपुरुषार्थतापत्तेः इति अपुरुषार्थतापत्तेः। कुतः अपुरुषार्थता? ज्ञायमानस्यैव तस्य पुरुषार्थत्वात्। केवलं सुखम् अस्ति इत्युक्ते पुरुषार्थः न भवितुमर्हति। मम सुखम् अस्ति किन्तु न अनुभूयते, तादृशं सुखं पुरुषार्थत्वं, तादृशं सुखं पुरुषार्थो न भवितुमर्हति। ज्ञायमानस्यैव तस्य पुरुषार्थत्वात्। ज्ञायमानं सुखम् एव पुरुषार्थो भवितुमर्हति, न तु अज्ञायमानं सुखम्। सुखम् अस्ति किन्तु मया न अनुभूयते इति चेत् तत् सुखं व्यर्थं भवति। अत एव शर्करा तद्भोजिनोरिवेति वैष्णवं मन्यानाम् उद्गारः इति चेत्, तस्मात् एवं एतत् सर्वं विचिन्त्य केचन वैष्णवं मन्याः इत्युक्ते ते आत्मनः वैष्णवाः इति वैष्णवान् मन्यन्ते।
वयं वैष्णवाः इति ते चिन्तयन्ति, वस्तुतः ते वैष्णवाः न भवन्ति। कुतः? भगवता विष्णुना किं प्रतिपादितम्? अद्वैतं प्रतिपादितं, किन्तु अद्वैतं तैर्नाङ्गीक्रियते इति कृत्वा ते वस्तुतः वैष्णवाः न भवन्ति, किन्तु वैष्णवं मन्याः। ते किं वदन्ति इति चेत् अद्वैतभावः मोक्षो न भवितुमर्हति। कुतः? अद्वैते सुखं न अनुभूयते। तस्मात् द्वैते एव मोक्षः भवितुमर्हति। तत्र दृष्टान्तोऽपि तैरुदाह्रियते। शर्करा तद्भोजिनोरिव इति। यथा शर्करा तद्भोजी तद्भोक्ता एतयोः भेदो भवति, भेदे सत्येव शर्करायाः रसम् अनुभवितुं शक्यते, शर्करायाः रसः अस्माभिरनुभवितुं शक्यते। यदि स्वयमेव कश्चन शर्करा भवति तर्हि सः शर्करायाः रसम् अनुभवितुं न शक्नोति। तथैव अस्माभिः ब्रह्मभावः न अपेक्षणीयः, किन्तु ब्रह्मणः सामीप्यमात्रम् अपेक्षणीयम्। ब्रह्मणः विष्णोः भगवतः सामीप्यम् एव मोक्षः, न भगवद्भावः एव इति तेषाम् अभिप्रायः। शर्करा तद्भोजिनोरिव इति वैष्णवं मन्यानाम् उद्गारः, तेषाम् उद्गारः, तेषां कथनम्, ईदृशं कथनम् एतदभिप्रायेण इति चेत् तस्मात् अद्वैतभावः आत्मा मोक्षो न भवितुमर्हति इति पूर्वपक्षः। नेत्याः तदा न एवं न भवति इति श्लोकस्थम् अन्यत् पदं योजयति। स्वतः सिद्धभावादिति। स्वतः सिद्धभावादित्युक्ते स्वप्रकाशज्ञानरूपत्वादित्यर्थः। आत्मा स्वप्रकाशज्ञानरूपः। तस्मात् आत्मनः स्वरूपस्य संवेदने अन्यस्य कस्यचित् व्यञ्जकस्य अपेक्षा न भवति। इदानीं संसारदशायां तु अज्ञानं वर्तते। अज्ञानम् आत्मनः स्वरूपम् आवृणोति, किन्तु यदा तदज्ञानम् अपगतं तदा तस्य आत्मनः स्वरूपस्य प्रकाशने व्यञ्जकं किमपि अपेक्षितं न भवति। कुतः? आत्मनः स्वप्रकाशज्ञानरूपत्वात्। तस्मात् मोक्षदशायां विनापि अन्यत् किमपि व्यञ्जकं सुखरूपत्वं सिद्धं भवति, अप्रतिबद्धं भवति। इदानीं स्थापयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम ओम।